इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी षोडशे G20 शिखर सम्मेलने सममेव कॉप 26 इत्येतस्य विश्व नेतृणां शिखर सम्मेलने च भागग्रहणाय ह्यः रात्रौ इटली यूनाइटेड किंगडम इत्येतयोः देशयोः पञ्चदिवसीय यात्रायै प्रस्थानं कृतवान्। प्रधानमंत्री नरेन्द्र मोदी ह्यः आसियान सम्मेलनं संबोधयन् उक्तवान् यत् महामार्याः कालनिकषे आसियान भारतयोः सम्बन्धः परिमार्जितः जातः। केन्द्रीय गृहमंत्री अमित शाह अद्य उत्तर प्रदेशस्य लखनऊ नगरे भाजपा दलस्य सदस्यता अभियानस्य आरम्भं करिष्यति। अपि च भारतेन राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं 370,000+ कोरोना प्रतिरोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। स्वस्थतामिति समभिवर्ध्य 2.98% संजाता। प्रियाः श्रोतारः, कोविड महामारी देशे इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थयन्ते यत् कोविड सूच्यौषधम् अवश्यं स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरणं धारयन्तु, दैहिक दूरताम् पालयन्तु, पाणिपादं च यथा समयं प्रक्षालयन्तु, औषधम् अपि समवधानता अपि। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्र मोदिना G20 इत्याख्ये वैश्विक नेतृणां कॉप 26 इति कार्यक्रमे च प्रतिभागितायै पञ्चदिवसीय यात्रायै ह्यः रात्रौ प्रस्थानं कृतम्। षोडशतमे अस्मिन् सम्मेलने प्रतिभागितायै श्रीमोदी अस्य मासस्य 30 दिनांके इटली देशस्य रोम नगरं प्राप्स्यति। सः तत्र इटली देशस्य प्रधानमन्त्रिणा मेरियो दरागी इत्यमुना समं मिलिष्यति। G20 इति सम्मेलनानन्तरं श्रीमोदी वैश्विक नेतृणां कॉप 26 इति कार्यक्रमाय ब्रिटेन देशस्य ग्लासगो नगरं प्रति प्रस्थास्यति, यस्मिन् जलवायु परिवर्तनादि चिन्ताप्रद विषयेषु परिचर्चा संभाविता अस्ति। प्रधानमन्त्री नरेन्द्र मोदी आसियान सम्मेलनं सम्बोधयन् उक्तवान् यत् महामार्याः कालनिकषे आसियान भारतयोः सम्बन्धः परिमार्जितः जातः। ह्यः 18वें आसियान भारत शिखर सम्मेलने सः उक्तवान् यत् कोविड कारणेन सर्वेपि जनाः संकटापन्नाः जाताः। एषा संघर्षपूर्णकालः भारतासियानयोः मित्रतायाः परीक्षाकालः अपि आसीत्। प्रधानमन्त्री उक्तवान् यत् 2020-2023 वर्षे भारतासियानयोः सहयोगस्य 30 वर्षाणि पूरितानि भविष्यन्ति। भारतदेशश्च स्वतन्त्रतायाः 75वें वर्षं पूरयिष्यति। प्रधानमन्त्री उक्तवान् यत् भारतम् एतं वर्षं द्वयोः देशयोः मैत्रीवर्षरूपेण परिपालयिष्यति। केन्द्रीय गृहमन्त्री अमित शाह अद्य उत्तर प्रदेशस्य लखनऊ नगरे भाजपा दलस्य सदस्यताभियानस्य आरम्भं करिष्यति। असौ अद्य प्रातः लखनऊ नगरं प्राप्स्यति। अमित शाह डिफेंस एक्सपो इत्यस्मिन् स्थाने भाजपा दलस्य सदस्यताभियानस्य आरम्भं करिष्यति। समारोहे केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधान, भाजपा दलाध्यक्ष स्वतन्त्रदेव सिंह, योगी आदित्यनाथ, अन्य मन्त्रिण च उपस्थिता भविष्यन्ति। इतः परम् असौ इन्दिरा गांधी प्रतिष्ठाने दलस्य वरिष्ठ कार्यकर्तृन् सम्बोधयिष्यति। भारतेन राष्ट्रव्यापि सूच्यौषध प्रयोगाभियानान्तर्गतं 370,000+ कोरोना प्रतिरोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। एतस्मिन् 270,000+ प्रथममात्रिक सूच्यौषधानि, 32,000+ यावत् द्वितीयमात्रिक सूच्यौषधानि सम्मिलितं सन्ति। केन्द्रीय स्वास्थ्य मन्त्रालयः समसूचयत् यत् ह्यः 66,00,000+ सूच्यौषधानि प्रदत्तानि। स्वस्थतामिति समभिवर्ध्य 2.98% संजाता। इति वार्ताः।